प्रातस्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनाशम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयाङ्गद शोभमानं पुण्ड्रेक्षु चापकुसुमेषु सृणीर्दधानाम् प्रातर्नमामि ललिता चरणारविन्दं भक्तेष्टधाननिरतं भवसिन्धुपोतं पद्मसनादिसुरनायक पूजनीयं पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यं प्रातस्तुवे परशिवां ललितां भवानीं त्रयन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनामौनीषु कामेश्वरीति कमलेति महेश्वरीति शेषाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरे त्रिपुरेश्वरीति एकलोक पञ्चमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्।